गुरु नमः शरीरं स्वरूपं तथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यम् मनश्चेन लग्नं गुरोरं रिपद्मि ततः किं ततः किं ततः किं ततः किम् धनं पुत्रपौत्रादि सर्वम् गृहम् बान्धवा जातम् मनश्चेतलग्नम् पुरोरङ्क्तं तत किं तत किं तत कि षडङ्गादिवेदो मुखे शास्त्रविद्यावित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान स्वदेशेषु धन्य सदाचारवृत्तेषु मत्तो न चाल्या मनश्चेतलग्नं गुरोरं विपद्य किं तत किं कता किं किम् क्षमामण्डले भोपभोपालवृन्दै सदा सेवितं यस्य पादारविन्दम् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दीक्षुदानप्रतापाज्जगद्वस्तु सर्वं करे यत्प्रसादात् गुरोरं विपत्मि ततः किं ततः किं ततः किं ततः किम् न भोगेन योगेन बाबाजिराजौ न तान्तामुखेनैव वित्तेषु चित्तम् मनश्चेन लग्नं गुरोरङ्ग्रिपद्मे ततस् किं ततः किं ततः किं ततः किम् न देहे मनो वस्तते मे त्वनर्धे मनश्चेतलग्नम् गुरोरङ्घ्रिपक्विं ततः किं ततः किं ततः किं ततः किम् गुरो कं यः पटेत् पुण्यधेहि यतिर्भोपतिब्रह्मचारी जगेहि लभे द्वाञ्छितार्थं पदं ब्रह्मसञ्ज्ञम् भूरोरुक्तवाक्ये मनो यस्य लग्नम्